श्री हयग्रीवाष्टोत्तरशतनामस्तोत्रम्। शृण्वन्तु ऋषयः सर्वे हयस्याष्टोत्तरं शतम्। हयग्रीवो महाविष्णुः केशवो मधुसूदनः। गोविन्दः पुण्डरीकाक्षो विष्णुर्विश्वम्भरो हरिः। आदित्यः सर्ववागीशः सर्वाधारः सनातनः। निराधारो निराकारो निरीशो निरुपद्रवः। निरञ्जनो निष्कलङ्को नित्यतृप्तो निरामयः। चिदानन्दमयः साक्षी शरण्यः सर्वदायकः। श्रीमान् लोकत्रयाधीशः शिवः सारस्वतप्रदः। वेदोद्धर्ता वेदनिधिर्वेदवेद्यः प्रभूत्तमः। पूर्णः पूरयिता पुण्यः पुण्यकीर्तिः परात्परः। परमात्मा परज्योतिः परेशः पारगः परः। सर्ववेदात्मको विद्वान् वेदवेदान्तपारगः। सकलोपनिषद्वेद्यो निष्कलः सर्वशास्त्रकृत्। अक्षमाला ज्ञानमुद्रा युक्तहस्तो वरप्रदः। पुराणः पुरुषश्रेष्ठः शरण्यः परमेश्वरः। शान्तो दान्तो जितक्रोधो जितामित्रो जगन्मयः। जन्ममृत्युहरो जीवो जयदो जाड्यनाशनः। जपप्रियो जपस्तुत्यो जापकप्रियकृत्प्रभुः। विमलो विश्वरूपश्च विश्वगोप्ता विधिस्तुतः। विधीन्द्रशिवसंस्तुत्यः शान्तिदः क्षान्तिपारगः। श्रेयप्रदः श्रुतिमयः श्रेयसाम्पतिरीश्वरः। अच्युतोऽनन्तरूपश्च प्राणदः पृथिवीपतिः। अव्यक्तो व्यक्तरूपश्च सर्वसाक्षी तमोहरः। अज्ञाननाशको ज्ञानी पूर्णचन्द्रसमप्रभः। ज्ञानदो वाक्पतिर्योगी योगीशः सर्वकामदः। महायोगी महामौनी मौनीशः श्रेयसाम्पतिः। हंसः परमहंसश्च विश्वगोप्ता विराट् स्वराट्। शुद्धस्फटिकसङ्काशो जटामण्डलसंयुतः। आदिमध्यान्तरहितः सर्ववागीश्वरेश्वरः। नाम्नामष्टोत्तरशतं हयग्रीवस्य यः पठेत्। वेदवेदाङ्गवेदान्तशास्त्राणां पारगः कविः। वाचस्पतिसमो बुद्ध्या सर्वविद्याविशारदः। महदैश्वर्यमासाद्य कलत्राणि च पुत्रकान्। अवाप्य सकलान् भोगान् अन्ते हरिपदं व्रजेत्। इति पराशरपुराणे अगस्त्यनारदसंवादे हयग्रीवाष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्।